नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् ब्रह्मणः तवः भुवननिर्मितिः इति नवम अध्यायात् समुद्धृतः षष्ठः श्लोकः अहमत्र पठामि। किरीटमकुडोल्लसत्कडगहारकेयूरयुक् मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलाय कुसुमप्रभं गलदलोल्लसत्कौस्तुभं वपुस्त्वदयि कमलजन्मने दर्शितम्। श्लोकस्य पदच्छेदः। किरीटमकुडोल्लसत् कडगहारकेयूरयुक् मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलदलोल्लसत्कौस्तुभं वपुः त्वद् अयि भावये कमलजन्मने दर्शितम्। अथ श्लोकस्य अन्वयः। किरीटमकुडोल्लसत् कडगहारकेयूरयुक् मणिस्फुरितमेखलं सुपरिवीतपीताम्बरं कलाय कुसुमप्रभं गलदलोल्लसत्कौस्तुभं कमलजन्मने दर्शितम् अयि तद् वपुः भावये। अनन्तरं श्लोकस्य सारांशः। हे भगवन्, किरीटमकुडाभ्यां प्रकाशमानं कङ्कणमालाकेयूरादिभिः परिशोभितं रत्नैः प्रकाशितमेखलं पीताम्बरेण परिवेष्टमानं कलयकुसुमकान्तियुक्तं कण्ठप्रदेशे ज्वलत् कौस्तुभरत्नयुक्तं च ब्रह्मणे प्रदर्शितं भवतः तद् गात्रम् अहं ध्याये। धन्यवादः।